श्रीरामः सच्चिदानन्दो गोविन्दः परमेश्वरः विष्णुर्जिष्णुर्महाविष्णुर्प्रभविष्णुर्महेश्वरः लोककर्ता जगन्नाथो महीकर्ता महाजशाः महर्षिः कपिलाचार्यो लोकचारी शुरोहरि संसारपालकः एकोनेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहुः शतबाहुः सहस्रकाः पद्मपत्र विशालाक्षः पद्मगर्भ परोहरिः पद्महस्तो देवपालो दैत्यारी दैत्यनाशनः चतुर्मूर्तिश्चतुर्बाहुश्चतुराननसेवितः पद्महस्तश्चक्रपाणिः शङ्खहस्तो गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकरः सदा विश्वनाथः प्रीतिदश्च सर्वदेवा प्रियङ्करः विश्वव्यापी दारुरूपश्चन्द्र सूर्य विलोचनः गुप्तगन्धोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः सरस्वती मूलाधारः श्रीवत्सः श्रीदयानिधिः प्रजापतिः भृगुपति भार्गवो नीलसुन्दरः जोगमाया गुणारूपो जगज्योनीश्वरो हरिः आदित्यः प्राणयोद्धारी आदौ संसारपालकः कृपाविष्टः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा सुरपतिर्भूतपतिर्ब्रह्मचारी पुरन्दरः आकाशो
महामूर्तिर्विश्वमूर्तिर्महाबुद्धिः पराक्रमः सर्वबीजार्थचारी च द्रष्टवेदपतिः सदा सर्वजीवस्य जीवश्च गोपतिर्मरुतां पतिः मनोबुद्धिरहङ्कार कामाद्रिक्रोधनाशनः कामदेवः कामपालः कामङ्गः कामवल्लभः शत्रुनाशी कृपासिन्धुर्कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुः पिता सखा बालवृद्धस्तनूरूपो विश्वकर्मा बडो बडः अनेकमूर्तिः सततं सत्यवादी सतङ्गतिः लोकब्रह्मा बृहद्ब्रह्मा स्थूलब्रह्मा सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतस्य भूपतिः दुर्गपालः क्षेत्रनाथो रतीशो रतिनायकः बलि विश्व बलाचारी बलदो बलि वामनः दरहासः शरच्चन्द्रः परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमापाश्च स्वाहाकारः स्वधाकारः मत्स्यकूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनः श्रेष्ठो बृहरिः नरपालकः वनमाळी देहधारी पद्ममाळी विभूषणः मल्लिकामाळधारी च जातिजूति प्रियः सदा बृहत्पीता महापीता ब्राह्मणो ब्राह्मणप्रियः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बडो राज्ञं माङ्गल्यं सर्वमङ्गलः सर्वबलो देहधारी राज्ञं च बलदायकः नानापक्षी पतङ्गानां पावनो परिपालकः वृन्दावन विहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः सत्त्वं रजस्तमो बुद्धिरहङ्कार परोपिता आकाशङ्गः रविः सोमो धरित्री धरणीधरः निश्चिन्तो योगनिद्रश्च
कृपा